तन्नोरविद्ययदाजनं स्वाहा ॐ गणानामगणपतिगमवामहे कविं कवीनामवस्त्रवत्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानन्दन्नोरविद्ययदाजनं स्वाहा महागणाधिपतये नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदा सर्वजनं मे वशमानाय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदा सर्वजनं मे वशमानाय स्वाहा श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदा सर्वजनं मे वशमानाय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदा सर्वजनं मे वशमानाय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदा सर्वजनं मे वशमानाय स्वाहा गणपतये स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्त्यः प्रचोदयात् स्वाहा एकदन्ताय विद्महे सम्भाषमङ्कुशधारिणं रथं चालरथमस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलब्धाङ्गं रक्तपुष्टे सूजितं आविर्भूतं च शुक्रादे प्रकृतेः पुरुषात्परम् एवं ध्यायते नित्यं सा योगी योगिनं वरः महागणपतये इदं नमः गणपतये नमो भ्रमदपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये स्वाहा तत्रैव पितृभ्यो नमः आवाहयामि वरुणवायुर्मध्ये सप्तयक्षेभ्यो नमः आवाहयामि ईशान्यमध्ये गन्धर्वाप्सरेभ्यो नमः आवाहयामि ब्रह्म ईशान्यमध्ये शृङ्खलाय नमः सप्तप्रजापतये नमः आवाहयामि ब्रह्मभक्तिर्मध्ये शृङ्खलाय नमः सदाय पितृभ्यो नमः आवाहयामि ब्रह्मयहर्मध्ये ब्रह्मसोमर्मध्ये लिङ्गे स्कन्दाय नमः आवाहयामि तदुत्तरे नन्दीश्वराय नमः आवाहयामि ईशान्ये आवाहयामि पूर्वे इन्द्रपतितो वज्राय नमः आवाहयामि अग्निनाथाय नमः आवाहयामि नवनिताय सन्ध्याय नमः आवाहयामि सहस्रवदेवाय नमः आवाहयामि वायुनितो अंकुशाय नमः आवाहयामि सोमसमीपे गदाय नमः आवाहयामि सर्वाय महाशिवाय गौतमाय नमः वायुवे वसिष्ठाय नमः उत्तरे शमदग्ने नमः ओम ईशान्ये नमः अरुन्धते नमः पश्चिमे उन्मत्तभैरवाय नमः वायुवे कपालभैरवाय नमः उत्तरे भीषणभैरवाय नमः ईशाने संहारभैरवाय नमः नमो भगवते रुद्राय ॐ अदत्मानकं शिवत्मारकं श्रीरुद्रं रूपं ध्याये सिद्धस्फटिकसङ्काशं त्रिनेत्रं पञ्चवक्त्रकं नित्यं शाश्वतं शुद्धमक्षरमव्ययं सर्वव्यापीनमीशान्त्रमैविश्वरूपिणम् अग्निकाण्डर्षिः अघोरघोरश्चेदिबीजलक्षया सकारश्चेदिकीलकं श्रीरुद्रो देवता रुद्रप्रित्यर्थनादविनियोगः अदातो रुद्रधानाभिषेकविव्याख्यस्यामः प्रयतो ब्रह्मधारे शुक्लवासा सप्तदक्षिणोद्यग्धेते तन्मुखमितामं देवतास्तावयेत ज्योतिष्ठताम् अग्नयरो अग्निनोतिष्ठेताम् ददाने रुद्रातिष्ठन्तो मूर्त्य आदित्यातिष्ठन्तो शिरसि महादेवतिष्ठतो शिखायं वामदेवतिष्ठतो पृष्ठे पिनाकितिष्ठतो पुरता शूलीतिष्ठतो वाशो शिवशङ्करो तिष्ठेताम् सर्वदा वायुतिष्ठतो तदा भयदर्भोग्निज्वालामाला इति यदा लिङ्गमङ्गतं मृत्यः ॐ अग्निर्मे वाजे
रुद्रवन्दिषाय नमः नन्दिनीशाय नमः रवीशानाय नमः सुदेवाय नमः उज्ज्वलाय नमः गणेभ्यो गणपतिभ्यो नमः स्वाहा केशभ्यो नमः स्वाहा नमो रथेभ्यो रथेभ्यो नमः स्वाहा नमो रथेभ्यो रथपतिभ्यो नमः स्वाहा नमः सेनाभ्यसेननिभ्यो नमः स्वाहा नमः शत्रुभ्यसङ्ग्रहितृभ्यो नमः स्वाहा नमो कुलालेभ्य कर्मरेभ्यो नमः स्वाहा नमः पुञ्जिष्ठविनिषादेभ्यश्च नमो स्वाहा नमो इषुकृद्भ्यो दन्नकुद्रभ्यश्चो नमः स्वाहा नमो मृगायुभ्यश्वनिभ्यश्चो नमः स्वाहा नमः श्वभ्यश्वापतिभ्यश्चो नमः स्वाहा नमः सर्वाय तपशपदहे च नमः स्वाहा नमो नीलग्रीवादिगण्डाय स्वाहा नमः कपर्दिने च युक्तकेशाय स्वाहा नमः साद्राशन्मने च स्वाहा नमो गिरीशाय च शिपिविष्टाय स्वाहा नमो मीडुस्तमाय दशमदे च स्वाहा नमो रस्वाय च वामनाय च स्वाहा नमो बृहदे च वर्ष्यदे च स्वाहा नमो रुद्राय च संवृद्वने च स्वाहा नमो अग्र्याय च प्रथमाय च स्वाहा नमः शवे च जिराय च स्वाहा नमो नाद्याय वैशन्दाय नम ईर्ष्याय तप्याय नम वात्याय रेश्म्याय नम वास्तव्याय वास्तवाय नम
ॐ
त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनार्वत्यार्मुक्षीयमामृतात् ओर्वोत्तरं जम्दां स्वाहा
ಸತ್ಭಕ್ತಿ ಸೇರಿದಂತೆ ಪ್ರಾರ್ಥನೆ ಯಮುನಾ ಮುರಂಜಿ ನಿರಂತರ ಮಂದಿಗಳು ಮತ್ತು ಪುರಸ್ಕಾರ ವೇದಿಕಾ ಕಾರ್ಯಕ್ರಮ ಯಶಸ್ಸನ್ನು ನಡೆದುಕೊಂಡಿದ್ದಾರೆ. ಆ ಪ್ರಕಾರ ಇಂದಾದ ಸಮಸ್ತ ದೋಷ ಪರಿಹಾರ ನಮ್ಮನ್ನು ಜನ್ಮರಾಜ ಪತ್ನಿ ದಶಗಂಟಕ ಪರಿಹಾರಗೋಸ್ಕರ ಆದಿತ್ಯಾಯನ ಹೋಗ್ರಾ ದೇವತೆಯನ್ನು ಹಿಡಿದುಕೊಳ್ಳುವ ಮಹಾಮೃತ್ಯುಂಜಯ ಯಾಗ ಮಾಡಿಕೊಂಡು ಆಡಳಿತಕ್ಕಾಗಿ ಸಮೀಪ ನಿರ್ಧಾರ ಅಧ್ಯಕ್ಷರಲ್ಲಿ ಪದಾಧಿಕಾರಿ ನಿಮ್ಮಂತ ಸಂಕಲ್ಪ ಪ್ರಕಾರ ಈ ಮಂತ್ರ ವಶಪಡಿಸಿದ ಮನಾದ ರೈತರಿಗೆ ಮಂತ್ರಗಳಾದ ಕಾರಣ ಆ ಭಾವನೆ ರೇಖಾದಿ ರಕ್ತೇಶ್ವರಿ ಪ್ರಯಾಣಿಸಿದ ಕಾಪುಯ ಕಡೆ ರಾಲ ಅಂತರ್ಮಕ ಇದು ಸತ್ಪತ್ತಿನ ಮಾತ್ರ ಪರಿರಕ್ಷಣ ಮಂಡಲ ಮಂತ್ರಿಯ ಪೂರ್ವಸ್ಕಾರ ಮಂತ್ರ ಯಜ್ಞವನ್ನು ಶಾಸ್ತ್ರದ ಅಭ್ಯುತ್ತನ ಐದು ಭಗವಂತಿಯ ಮಹಾಮಂತ್ರಿಗೆ ನಿರೂಪಣೆ ಮಹಾದೇವನ ಮಂತ್ರ ರಕ್ಷಾತ್ಮಕ ಮಹಾದೇವಿಗೆ ಐಷ ಆರೋಗ್ಯ ಭಾಗ್ಯ ಉದ್ಯೋಗ ಯಾವಾಗ ನಾನೀ ಮಂದಿರಗಳು ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ರಾಮಚಂದ್ರ ಮಹಾ ಕಾರ್ಯಕ್ರಮ ಯಶಸ್ಸಾಧಕ ಏಕ ಸರ್ಪಕ್ಕೆ ಬಂಡಾರ ಜಯಂತಿಗಳು ಆ ಕಂಡದ ಮಹಾ ವಿಷಯ ಆ ಭಾವನ ಪ್ರತಿಯೊಂದು ಕಾರ್ಯಕ್ರಮ ಪೂರ್ಣಪಾದಗೊಳ್ಳುತ್ತದೆ. ಆದಿತ್ಯಾದಿ ನವಗ್ರಹ ದೇವರ ಮಹಾಮಂತ್ರಿ ದೇವರ ಸೈದಾಭಿಷೇಕದ ಸರ್ವಶ್ರೀ ಸೈದಾನ ಪ್ರತಿಯೊಂದು ಪೂರ್ವದ ಪ್ರಮಿದಾನ ಪೂರ್ಣಮದಚ್ಚತೆ ಗೋವಿಂದ ಪೂರ್ಣಗಾಯ
कुबेराय वैष्णवनाय महाराजाय ते नमः। महामृत्युंजयाभ्यो नमः। वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि। काले वक्षतो मज्जन्या पृथिवीश सजारणे देशोऽयं शोभरहितो सज्जनातन् निर्भया तुलसी प्रजाभ्या परिपालयन्तां न्यायेन मार्गेण महिमैष गोब्राह्मणेभ्यः शुभमस्तनित्यं लोकाः समस्ताः सुखिनो भवन्तु सर्वे जनाः सुखिनो भवन्तु समस्तं मङ्गलानि भवन्तु।